ॐ नमो भगवते वासुदेवाय। सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्मकर्म च भूयः पप्रच्छतं ब्रह्मन् व्यासः सत्यवती सुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोद्भवान्। स्वायम्भुवकया वृत्त्या वर्तितन्ते परं वयः कथं चेदमुदस्राक्षीः काले प्राप्ते कलेवरं प्राक्कल्पविषयामेतां स्मृतिन्ते सुरसत्तम। न ह्येष व्यवधात् काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिर्मम वर्तमानो वयस्याद्ये तत एतदकारशम्। एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनम्। सा स्वतन्त्रा न कल्पासीद्योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषा दारुमयी यथा। अहं च तद्ब्रह्मकुले ऊषिवांस्तदपेक्षया दिग्देशकालाब्जुत्पन्नो बालकः पञ्चहायनः। एकदा निर्गतां गेहाद्दुहन्तीन्निशिगां पथि सर्पोदशत्पदा स्पृष्टः कृपणां कालचोदितः। तदा तदहमीशस्य भक्तानां शमभीप्सतः अनुग्रहं मन्यमानः प्रातिष्ठन् दिशमुत्तराम्। स्फीताञ्जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटखर्वटवाटीश्च वनान्युपवनानि च चित्रधातुविचित्राद्रीनिभभग्नभुजद्रुमान्। जलाशयाञ्छिवजलान्नलिनीः सुरसेविताः चित्रस्वनैः पत्ररथैर्बिभ्रमद्भ्रमरश्रियः नलवेणुशरस्तम्भकुशकीचकगह्वरम्। एक एवातयातोऽहमद्राक्षं विपिनं महत् घोरं प्रतिभयाकारं व्यालोलोकशिवाजिरम्। परिश्रान्तेन्द्रियात्माहं दृक्परीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः। तस्मिन्निर्मनुजेरण्ये पिप्पलोपस्था स्थितः आत्मनात्मानमात्मस्थं यथा श्रुतमचिन्तयम्। ध्यायतश्चरणां भोजं भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृद्यासीन्मेषणैर्हरिः। प्रेमातिभरनिर्भिन्नपुलकाङ्गोतिनिर्वृतः आनन्दसंप्लवे लीनो नापश्यमुभयं मुने। रूपं भगवतो यत्तन्मनः कान्तं शुचापहम् अपश्यन् सहसोत्तस्थे वैक्लव्याद्दुर्मना इव। दिदृक्षुस्तदहं भोजः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्यमवितृप्त इवातुरः। एवं यतन्तं विजने मामाहागोचरो गिरा गम्भीरश्लक्ष्णया वाचा शुचः प्रशमयन्निव। हन्तास्मिन् जन्मनि भवान् मामान् द्रष्टुमिहार्हति अविपक्वकषायाणां दुर्दर्शोऽहं कुयोगिनां। सकृद्यद्दर्शितं रूपमेतत्कामायते नघ मत्कामः शनकैः साधुः सर्वान् मुञ्चति हृच्छयान्। सत्सेवया दीर्घया ते जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामसि। मतिर्मयि निबद्धेजं न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात्। एतावदुक्त्वोपरराम तन्महद्भूतं नभो लिङ्गमलिङ्गमीश्वरम्। अहं च तस्मै महतां महीयसे शीर्ष्णावनामं विदधेऽनुकम्पितः। नामान्यनन्तस्य हतत्रवः पठन् गुह्यानि भद्राणि कृतानि च स्मरन्। गां पर्यटं स्तुष्टमनागतस्पृहः कालं प्रतीक्षन् विमदो विमत्सरः। एवं कृष्णमतेर्ब्रह्मन्नसक्तः श्यामलात्मनः कालः प्रादुरभूत्काले तडित्सौदामनी यथा। प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणोऽन्यपतत्पाञ्चभौतिकः।
कल्पान्त इदमादाय शयानेऽम्भस्युदन्वदः शिशजिषोरनुप्राणं विविशेऽन्तरहं विभोः सहस्रयुगपर्यन्ते उत्थायेदं सदृक्षतः मरीचिमिश्रा ऋषजः प्राणेभ्योऽहं च जज्ञिरे अन्तर्बहिश्च लोकां स्त्रीन् पर्येम्यस्कन्दितौ व्रतः अनुग्रहान् महाविष्णोरभिघातगतिः क्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषितां मूर्च्छजित्वा हरिकथां गायमानश्चराम्यहम् प्रगायत स्ववीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातुरचित्तानां मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपथैः कामलोभहतो मुहुः मुकुन्दसेवया यद्वत्तथात्माद्धानशाम्यति सर्वं तदिदमाख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मतोषणम् सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणां रणयन् ययौ यादृच्छिको मुनिः अहो देवर्षिधन्योऽयं यत्कीर्तिं शार्ङ्गधन्वनः गायन्वाद्यन्निदं तन्त्र्या रमयत्यातुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।